सुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरच्चार्तेषु विघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि धर्म प्रोञ्चित कैतवोऽत्र परमा निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरहो रसिबाहुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयात् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमदितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लक्षयति गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः दिवेदै स्वाङ्गपदक्रमपोनुषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम भूतेर्महद्भिर्य इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भवान् वचांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अदद्वाविंशतितमोऽध्यायः मैत्रेय उवाच जनेषु प्रगृणस्त्वेवं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनय चत्वार सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा व्योम्नोऽवत्तरचोषिजा लोकान् पापान् कुर्वत्य सानुगोचष्टलक्षितान् तदर्शनोद्गतान् प्राणान् प्रत्यादिस्तुतिबोधितः ससद्यास्यानुगो वैन्य इन्द्रियेशो गुणानिव गौरवात्यन्त्रितः सभ्यः प्रश्रयानदकन्दरक विधिवत् पूजयाश्चक्रे गृहीताद्यर्हणासनान् तत्पादशौचसलिर्लैमार् अजिदाळताळगबन्धनः तत्र शीलवदां वृत्तम् आचरन्मानयन्निव फाडकासन आसीनान् स्वधिष्णे शिवपावगान् श्रद्धा संयम संयुक्तः प्रीतप्राकब्बवाग्रजान् पृथुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायनाः यस्य वो दर्शनं ह्यासीत् दुर्दशानां च योगिभिः किं सद्य दुर्लभतर इह लोके परत्र च यस्य विप्रा प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटौपितान् यदा सर्वदृशं सर्व आत्मानं येस्य हेतवः अदना अभिते धन्याः साधवो गृहमेदिनः यद्गृहाह्युर्वराम्भूत्य तृणभूमीश्वरावहाः व्याळाय दद्रुमवैते अपि त्यक्ताखिलः सम्पदः यद्गृहातीर्थपादीय पादतीर्थविवर्जिताः स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षवः चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्न कुशलं नादा इन्द्रियार्थार्थभेदिनां व्यसनाभाव एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामेषु नेष्यते कुशला कुशला यत्र न सन्ति मदिवृत्तयः तदहं कृतविश्रम्भः सुहृदो वत्सपस्विनां सम्प्रेच्छद्भव एतस्मिन् क्षेमकेनाञ्जसा भवेत् व्यक्तमावक्मनात्माना भगवानात्मन भावनाः स्वानामनुग्रहाय मां सिद्धरूपी चरत्यजः मैत्रेय उवाच पृथोस्तसूक्तमाकर्ण्य सारं षष्ठोमितं मधु स्मयाम इव प्रीत्या कुमार प्रत्युवाचः सनत्कुमार उवाच साधु पृष्टं महाराज सर्वबोधहितात्मना भवदा विदुषा चापि साधूनामधिरीदृशी सङ्गमः खलु साधूनाम् उभयेषां च सम्मतः
यत्सम्भाषण सम्प्रश्नः सर्वेषां विदनो दिशम् अस्त्येव राजन् भवतो मधुविषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विदुनोति नैष्टिकी कामं कषायं मलमन्दरात्मनः शास्त्रेषु यानेव सुनिश्चितो नृणां क्षेमस्य सद्रग्यमृजेषु केतुः असङ्ग आत्मव्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणे च यां सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवकथया पुण्यया च अर्थेन्द्रियामासगश्रोष्ट्यतृष्णया तत्सम्मदानाम परिग्रहेण च विविक्तरुज्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्यचर्यया स्मृत्या मुकुन्दाचरिग्रसीदुनां यमैरागामृतनैर्यमश्चाप्यनिन्दया निरीकया द्वन्द्वतितिक्षया च हरिर्मुहुस्तत्परकर्णपूर गुणाभिधानेन विजृम्भमाणया भक्त्याख्यसङ्गः सदसत्यदात्मनि स्यानिर्गुणे ब्रह्मणि चाञ्चसारथिः यदा रतिर्ब्रह्मणि नैष्टिकी पुमान् आचार्यवान् ज्ञानविरागरं हसां दहत्य वीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिबोधितोऽग्निः दग्धाशयो मुक्तसमस्तदुर्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद्यवदानं पुरस्तात् स्वप्ने यदा पुरुषस्तद्विनाशे आत्मानमिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपादौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावपि पुरुषः आत्मनश्च परस्यापि विदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टैर् आक्षिप्तं ध्यायतां मनः चेदनां हरते बुद्धेः स्तम्भस्तोऽयमिव ह्रदात् भ्रश्यत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशस्मृतिक्षये तद्रोधं कवयः प्राहुर् आत्मापह्नवमात्मनः नादपरतरो लोके पुंसस्वार्थव्यतिक्रमः यदन्त्यन्यस्य प्रेयस्त्वम् आत्मनः स्वव्यक्तिक्रमात् अर्थेन्द्रियार्थाभिध्यानम् सर्वात्मत्पावह्ननो नृणां भ्रंशितो ज्ञानविज्ञानादेनाभिशक्तिमुख्यतां न कुर्यात् कर्हिचित् सङ्गं तमस्तीव्रं तिरीतिषु धर्मार्थकाममोक्षाणां यदत्यन्तविघातकं तत्राभिमोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्यार्थो यदो नित्यं कृतान्तभयसंयुधः परे परे च ये भावा गुणव्यधिकरादनु न तेषां यद्यदेत्क्षेमम् ईशविध्वंसिताशिषां तत्त्वं नरेन्द्रजगदाम् अदत्तस्तुषां च देहेन्द्रियासुधिष्णानाम् आत्मभिरावृतानां यक्षत्रविप्तपदया हृदि विश्वगाभिः प्रत्यक्षकात्सि भगवान् तमवेहि सोऽस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेक विदुदिस्रजिवाहि बुद्धिः तं नित्यमुक्तपरिशुद्ध विबुद्धतत्त्वं प्रत्यूढकर्म कलिल प्रकृतिं प्रपद्ये यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितमुद्गदयन्ति सदन्दः तद्वन्नरिक्तमतयो यदयोभिरुद्ध स्त्रोतो गणस्तामरणं भज वासुदेवं क्रच्रो महानिकभवार्णमवप्लवेषां षड्वग्क्रममुत्सुकेन तितिशरन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्क्रिं कृत्वोडूपं व्यसनमुत्तरदुस्ततोर्णं मैत्रेयोवाच स एवं ब्रह्मपुत्राणा कुमारेणात्मनमेधसा दर्शिदात्मधि सम्यक् प्रशस्योवाच तं नृपः राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्थानुकम्बिना तमापादयितुं ब्रह्मन् भगवन् यूयमागदाका निष्पादितश्च कार्तियनेन भगवद्दीर्घर्णानुभिः साधुचिष्टं हि मे सर्वम् आत्मना सह किं तदे प्राणादरा सुधा ब्रह्मन् गृहाच सपरिच्छदाः राज्यं बलं महीकोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं सदादि च तस्यैवानुग्रहेणानं भुजन्ते क्षत्रियादय यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्त्वद्भद्रकरुणा स्वकृतेन नित्यं को नाम तत्प्रकृतकरोति विनोदपात्रं मैत्रेय उवाच
आत्मयोगपदय आदिराजेन पूजिताः शीलं तदीयं शंसन्द केवुर्बन्निमिषदां नृणां वैन्यस्तु दुर्यो महदां संस्थित्यात्मशिक्षयाम् आप्तकाममिवात्मानं मेन आत्मन्यवस्थितः कर्माणि च यदा कालं यदा देशं यदा बलं यदोचितं यदा वित्तम् अकरोत् ब्रह्म सात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्ग समाहितः कर्माध्यक्षं च मन्वान आत्मानं प्रकृते परं गृहेषु वर्तमानोऽपि स साम्राज्यश्रियान्वितः नासचन्देन्द्रियार्थेषु निरहं मतिरक्रवर्ध एवमध्यात्मयोगेन कर्माण्यन्युसमाचरन् पुत्रानुत्पादयामास पञ्चाशिष्यात्मसम्मदान् विजिताश्वं धूम्रकेशं हर्यश्चन्द्रविणं विरकं सर्वेषां लोकपालानां ददारैकपृदुर्गुणान् गोपीदाय जगत्सृष्टेः काले स्वे स्वेच्युतात्मकः मनोवाक्वृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाकां राजेत्यर्धानादमेदं सोमराज इवापरः सूर्यवद्विसृजन् गृह्णन् प्रदपञ्च भुवो वसु दुर्धरक्षस्तजे सेवा निग्मघ्नेन्द्र इव दुर्जयः तिदिक्षया दरित्रीव दौरिवाभीष्टदोदृणां वर्षति स्म कदा कर्मं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षयाम् आश्चर्य हिमवानिव कुबेर इव क्लोशाढ्यो गुप्तार्थो वरुणो यदा मादरिष्वेव सर्वात्मा बलेन सह सौजसा आविशक्यधिका देवो भगवान् भूधराडिव कन्दर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवर्णृणां प्रभुत्वे भगवानजः बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरिः भक्त्या गोकुरु विप्रेषु विश्वक्सेनानुवर्तिषु ह्रिया प्रश्रयशीलाभ्याम् आत्मतुल्यपरोद्यमे कीर्त्योरद्विदया पुंभि स्त्रैलोक्यत्तत्र तत्रक प्रविष्टकर्णरन्ध्रेषु स्त्रीणां राम सदामिव इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुरुजे द्वाविंशतितमोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। थैंक यू।